ॐ ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनम्। प्रयव्रतस्य प्रियपुत्रभूतात् राजतुदितो गिणाभिः त्वां दृष्टवानिष्टतमिष्टमध्ये तदैव दुश्चैकृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमार्त्यमाणः स्वयं जनीष्ये हमरिब्रवाणः धीरोददा बर्हिषि विश्वमूर्ते नाभिप्रियाय मदमेरुदेव्यां त्वां सतो भूरिषभावितानः प्रभाविता देशजनप्रमोदः त्वयि त्रिलोके भ्रतिराजभारं निधाय नाभिसगमेरुदेव्या तपोवनं प्राप्य भवनिषेवे कथं किलानन्दपदं पदन्ते इन्द्रस्वदुत्कर्ष कृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वन्निजयोगसत्या स्वदर्शनेन त्व्यददा स्ववर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् आतोत्वगन्नात् मदराशयोऽपि अजीजनत्तत्र सदन्दनूजम् येषाङ्किषीतो परतोक्रजन्म न वा भवान् योगी वरा नवान्ये त्वबालयान् भारतवर्षखण्डान् सैकाद्वतीसितस्तव शेषपुत्राः तवो भूसुरभूयमीयुः युक्त्वा सुधेभ्यतो मुनीन्द्रमध्ये विरक्तिभक्त्यन्विदमुख्यमार्गम् स्वयं गतः पारमहंसवृद्धिम् आधा जडोन्मत्तपिशाचचर्याम् भरात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमाणः विकारहीनो विचचार कृष्णा महीमहीनात्मरसाभिलीनः सयुव्रतङ्को मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपम् तवाहृताङ्कः कुडकाचले त्वं तभान्ममाभा गुरुवादनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अत एकविंशतितमं जम्बूद्वीपादिषु भगवदुपासनप्रकारवर्णनम्। मध्योद्भवे भुवयिलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजि सर्वेण मन्द्रनुदिभिः समुभाष्यमाणं सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम्। भद्रास्वनामक इलावृतपूर्ववर्षे भद्रस्य वोभे ऋषिभिः परिणूयमानं कल्पान्धगूढनिगमोत्तधरणप्रवीणं ध्यायामि देव अयशेषधनुं भवन्दं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषै परिसेव्यमानम् उद्दुङ्गशान्तधवलाकृतिमेघशुद्धज्ञानप्रदन्नरहरीं भगवन् भवन्तं वर्षे प्रतीचि ललिता मणिकेतुमाले लीला विशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिषु ततश्च निषेव्यमानं तस्या प्रयातृतकमादनुं भजे त्वां रम्येऽप्युतीचु खलु रम्यः नाम्नि वर्षे तत्वर्षनाथमनुवर्यसवर्यमाणं भक्तैकवत्सलमवसरः सरहृस्तु बान्धं मत्स्याकृतिं भुवननाथ भजे भवन्दं वर्षं हिरण्मया समाह्वयामौत्तरागम् आसीनमत्रि धृतिकर्मठकामठङ्गम्
संसेवदे पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परचिन्ययात्मन् किञ्चोदरेषु कुरुषु प्रिययादरण्या संसेविदो मगिदमन्द्रनुदिप्रभेदैः दंष्ट्राक्रकृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाविविघ्नानुदयज्ञवरागमूर्ते यां यां दिशां भवति किं पूषाकवर्षे संसेविदो अनुमदा दृढभक्तिभाजा सीताभिराम परमाबुधरूपशाली रामात्मकः परिलसन् परिवागि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ग्यहो नुदिवे समुभाष्यमाणः आकल्पकालमिग साधुजनाभिरक्षी नारायणो नरसख परिवागि भूमन् लाक्षेकरूपमयिसाल्मल इन्दुरूपं दीपे भजन्ति कुजना मणिवह्निरूपम् क्रौञ्चेन्दुरूपमदवायुमयञ्च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वध्रुवदिभिरुडुप्रहरैगहश्च पुच्छादिकेष्ववयवेष्वविकल्प्यमानैः त्वं सिंसुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पादालमूलभुविशेषधनुं भवन्दं लोलैककुण्डलविराजितगर्षशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुहेगनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासनप्रहारवर्णनम् एकविंशतितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते।